प्रिय प्रेक्षकाः नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर महाराज जी। विसा नियन्त्रणेषु कार्कश्येषु तत्सु उपरि पठनार्थम् अमेरिका राष्ट्रं प्रति गच्छतां छात्राणां संख्यायाम् अत्यन्तम् ऊनत्वं दरीदृश्यते इति पठनम्। अमेरिका राष्ट्रं विरुद्ध्य भारतराष्ट्र छात्राः उपरि पठनार्थं यूरोपियन राष्ट्रान् एव अवलम्बन्ते। विदेशे पठनार्थं साङ्केतिक वित्तसाहाय्यानि आचरितानि संघानि एव एषा वार्ता प्रचरन्ती वर्तते। अतीतवर्षम् अपेक्ष्य अस्मिन् वर्षे विसार्थम् अमेरिका राष्ट्रं प्रति प्रयत्नं कुर्वतां छात्राणां कृते 30% ऊनत्वं यूरोप्यन् राष्ट्रछात्राणां संख्यायां 60% वर्धनानि च रेखाङ्कितानि सन्ति। छात्राणां कृते इष्टराष्ट्राणि च जर्मनी, इटली, फ्रांस, नेदरलैंड, स्पेन, माल्टा, अयर्लैंड च भवन्ति। भारत यूरोप वाणिज्य समये याथार्थे सति अनेक छात्राणां यात्राविषये आधिक्यानि भवेयुरिति एजुटेक प्लाट्फॉर्म संघस्य स्थापकः श्री अक्षय चतुर्वेदी महोदयः अभिप्रैति स्म। विश्वस्मिन् प्रथम सुवर्णवीथिः दुबाई राज्ये प्रवर्तनमारभते। अतीतकाले प्रवर्तनम् आरब्धस्य सुवर्णजिल्लायाः भागरूपेण निर्मित सुवर्णवीथिः याथार्थे भविष्यति। सुवर्णनिर्मितरथ्याः अलङ्काराः, राजवीथि अट्टाः, वीथिदीपकाः अपि सुवर्णे एव निर्मिताः भवन्ति। आभरणशालाः, सुगन्धवस्तुशालाः, वस्त्रशालाश्च आहत्य सहस्रपरिमितं वाणिज्यशालाः तत्र आविर्भवन्ति। अस्मिन् वर्षे एव अस्य सुवर्णजिल्लायाः समारोहः सम्भविष्यतीति दुबाई निक्षेपसङ्घस्य मुख्यप्रबन्धनिदेशकः श्री मुहम्मद इब्राहिम अल शैबानी प्रस्तौति स्म। सुवर्णव्यापारम् अभिभाव्य पर्यटनमेखलासु च अस्याः सुवर्णजिल्लायाः आगमनम् उत्तेजनकरं भविष्यतीति कथ्यते। धन्यवादः।